परिवत्सराय भगवत्सराय नदां कहलः यज्ञं विहवेरुस्मास्यमुर्वायो वेदनन्वा ॐ साङ्गरहन्ये प्रियाय यदे इमान् जनतां संगृह्णानीति द्वादशारत्नेरसना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वैमुञ्जाः ऊर्ध्वमेवावरुन्धे चित्रा नक्षत्रं भवति चित्रं वा एतत् कर्म यदश्वमेधस्तमृद्ध्यै अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगद्गुरुमिनः जगद्रक्षणार्थं लीलयापतीर्णस्य श्रीसद्गुरुसाईनाथ चरणारदेवः उभयोः श्रीमद्वेदमार्गप्रतिष्ठापनाचार्यो भयवेदान्तप्रवर्तकाचार्य श्रीमत्परमहंसपरिव्राजकाचार्य ओम युवं वस्त्राणि हिमसावसादे यो रक्षितामन्नवो असर्गाः वादनवरदानीश्वरतेन विद्रा ओम अर्चन प्रार्थन प्रियमे